मूर्ध्न्यद्रेर्धातुरागस्तरुषु किसलयो विद्रुमौघः समुद्रे दिङ्मातङ्गोत्तमाङ्गेष्वभिनवनिहितः सान्द्रसिन्दूररेणुः सीम्नि व्योम्नश्च हेम्नः सुरशिखरिभुवो जायते यः प्रकाशः शोणिं नासौ खरांशोरुषसि दिशतु वः शर्म शोभैकदेशः अस्ताद्रीशोत्तमाङ्गे श्रितशशिनितमः कालकूटे निपीते यातिव्यक्तिं पुरस्तादरुणकिसलये प्रत्युषः पारिजाते उद्यन्त्या रक्तपीताम्बरविशदतरोद्वीक्षिता तीक्ष्णभानोः लक्ष्मीर्लक्ष्मीरिवास्तु स्फुटकमलपुटापाश्रया श्रेयसे वः नोदन्वाञ्जन्मभूमिर्न तदुदरद्भुवो बान्धवाः कौस्तुभाद्याः यस्याः पद्मं न पाणौ न च नरकरिपूरस्थली वासवेश्म तेजोरूपापरैव त्रिषु भुवनतलेष्वादधानाद्व्यवस्थाम् सा श्रीश्रेयांसि दिश्यादशिशिरमहसो मण्डलाग्रोद्गता वः रक्षन्त्वक्षुण्णहेमोपलपटलमलं लाघवादुत्पतन्तः पातङ्गाः पङ्क्वज्ञाजितपवनजवा वाजिनस्ते जगन्ति येषां वीतान्यचिह्नोन्नयमपि वहतां मार्गमाख्यातिमेरौ उद्यन्नुद्दामदीप्तिर्द्युमणिमणिशिला वेदिका जातवेदाः प्लुष्टाः पृष्ठेंशुपातैरतिनिकटतया दत्तदाहातिरेकैः एकाः क्रान्तकृत्स्नत्रिदिवपथपृथु श्वासशोषाश्रमेण तीव्रोदन्यास्त्वरन्तामहितविहतये सप्तयः सप्तसप्तेः अभ्याशाकाशगङ्गाजलसरलगला वाङ्नताग्राननावः मत्वान्यान् पार्श्वतोऽश्वान् स्फटिकतटदृशदृष्टदेहा द्रवन्ति व्यस्तेऽहन्यस्तसन्ध्येयमिति मृदुपदा पद्मरागोपलेषु सादृश्यादृश्यमूर्तिर्मरकतकटके क्लिष्टसूता सुमेरोः मूर्धन्यावृत्तिलब्धध्रुवगतिरवतु भ्रद्नवाहावलिर्वहा हेलालोलं वहन्ती विषधरदमनस्याग्रजेनाव्यकृष्टा स्वर्वाहिन्या सुदूरं जनितजवजया स्यन्दनस्यस्यदेन निर्व्याजं तायमाने हरितिमनिनिजे स्फीतफेनाहितश्रीः अश्रेयांस्यश्वपङ्क्तिः शमयतु यमुने वापरातापनीवः मार्गोपान्ते सुमेरोर्नुवति कृतनतौ नाकधाम्नां निकाये वीक्ष्य व्रीडानतानां प्रतिकुहरमुखं किन्नरीणां मुखानि सूते सूयत्यपीषज्जडगतिवहतां कन्धरार्धैर्वलद्भिः वाहानां व्यस्यताद्वः सममसमहरेर्हेषितं कल्मषाणि धुन्वन्तो नीरदालीर्निजरुचिहरिताः पार्श्वयोः पक्षतुल्याः तालूत्तानैः खलीनैः खचितमुखरुचश्च्योततालोहितेन उड्डीयेव व्रजन्तो वियतिगतिवशादर्कवाहाः क्रियासुः क्षेमं हेमाद्रिहृद्यद्रुमशिखरशिरश्रेणिशाखाशुकावः प्रातःशैलाग्ररङ्गे रजनिजवनिकापायसंलक्ष्य लक्ष्मीः विक्षिप्ता पूर्वपुष्पाञ्जलिमुडुनिकरं सूत्रधारायमाणः यामेष्वङ्केष्विवाह्नः कृतरुचिषु चतुर्ष्वेव जातप्रतिष्ठाम् अव्यात्प्रस्तावयन्वो जगदटनमहानाटिकां सूर्यसूतः